మార్గశిర మాసం విశిష్టత విశేష పర్వదినాలు తెలుసుకుందాం లక్ష్మీనారాయణుడికి అత్యంత ప్రీతికరమైన మాసం మార్గశిర మాసం ఈ మార్గశిర లక్ష్మీ లక్ష్మీవారం చేసే లక్ష్మీ పూజ చాలా విశిష్టమైనదిగా చెబుతారు మాసం అనేక పర్వదినాల సమాహారంగా చెబుతారు విష్ణువుకి ఎంతో ఇష్టమైన ఈ మాసంలో లక్ష్మీ పూజలు ఉపవాస దీక్షలు సకల శుభాలు కలుగజేస్తాయని చెబుతున్నారు మాసాన మాసానా మార్గశీర్షాహం అంటారు కృష్ణ భగవానుడు అంటే మార్గశీర్షం అంటే మార్గాలలో శ్రేష్టమైనదని ఉపయోగకరమైనదని అర్థం మార్గశిర మాసంలోనే కార్తికేయుడు కాలభైరవుడు దత్తాత్రేయుడితో పాటు భగవద్గీత అవతరించిన మాసం కూడా ఇదే కావడం విశేషంగా చెప్తారు ఈ నెలలో లక్ష్మీనారాయణుణ్ణి తులసి మాలతో పూజిస్తే విశేష ఫలితాలు ఉంటాయని అంటారు అలాగే ఈ మాసంలో వచ్చే గురువారాలలో మహాలక్ష్మిని పూజిస్తే ఆయుర ఆరోగ్యాలు సిరి సంపదలు వృద్ధి చెందుతాయని చెబుతారు ఆధ్యాత్మికంగా మానసిక శక్తిని ఇచ్చే ఈ మాసం చాలా శుభప్రదమైనదిగా చెబుతారు ఇక ఈ మాసంలో విశేష పర్వదినాల విషయానికి వస్తే మార్గశుద్ధ తదియనాడు ఉమామహేశ్వర వ్రతం చేస్తే చేసే ఆచారం అనాదిగా ఉంది మార్గశిర శుద్ధ పంచమి నాడు నాగపంచమి చేసే ఆచారం కూడా కొన్ని ప్రాంతాలలో ఉంది మార్గశిర షష్ఠి ఇది సుబ్రహ్మణ్య స్వామి జన్మదినం దీనినే సుబ్రహ్మణ్య షష్ఠి అని కూడా అంటారు ఈ విశేష పర్వదినాన్ని కూడా ఈ మాసంలోనే జరుపుకుంటాం ఇక మార్గశిర శుద్ధ అష్టమి కాలభైరవుని జన్మదినంగా చెబుతారు దీనిని కాలభైరవాష్టమి కూడా చెబుతారు మార్గశిర శుద్ధ ఏకాదశి గీతా జయంతిగా చెబుతారు భగవద్గీత లోకానికి అందిన రోజు ఇదేనని ధనుర్మాసం ఆరంభమైతే దీనిని వైకుంఠ ఏకాదశి అని లేదా ముక్కోటి ఏకాదశి అని చెబుతారు మార్గశిర శుద్ధ ద్వాదశి ద్వాదశిని మత్స్య ద్వాదశిగా చెబుతారు మార్గశిర పూర్ణిమను శ్రీ దత్త జయంతిగా జరుపుకుంటారు దీనినే కోరల పూర్ణిమ అని కూడా అంటారు ఇలా అనేక విశిష్టమైన పర్వదినాలు ఉండే మార్గశిర మాసంలో ఆధ్యాత్మిక వెల్లువిరుస్తుంది భగవద్గీతలోని మొదటి అధ్యాయం ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेता युयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहति च मुं व्यूढान्द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितानः काशिराजश्च वीर्यवान् भोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त मौजाश्च वीर्यवान् सौभद्रोद्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टा ये तान्निबोधद्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् प्रवीमिते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामाविकर्णश्च सौमदत् तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं भी पर्याप्तन्तिदमेतेषां बलं भीमाभिरक्षितम् भी अयनेषु च सर्वेषु यथाभागमवस्थिताः भीष्ममेवाभिरक्षन्तु भी भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योच्च शङ्खं दध्मौ प्रतापवान् ततः शङ्खाश्च भीर्यश्च पणवानकगोमुखाः सहसैवाभ्य सशब्दस्तु मुलोऽभवत् ततश्वेतैर्हैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्कौ प्रदध्मतुः पाञ्चजन्यं हृषी देवदत्तं धनञ्जयः पौण्रन्दध्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलस्सह देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासश्रीखण्डी च महारथः दृष्टद्युम्नो विराटश्च पराजितः ध्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुश् शङ्खान् दद्मुः पृथक् पृथक् सघोषो हृदया निव्यधारयत् नभश्च पृथिवीञ्चैव चैव व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते पांडवः। ऋषिकेशं तदा वाक्यम् इदमाहमहीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्छुता यावदेतान्निरीक्षेहै योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेहै ययेते ययेतेत्र समागताः धार्टराष्ट्रस्य दुर्बुद्धे युद्ध्ये प्रियचिकीर्षवः संजय उवाच एवमुक्तो हृषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्म रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थपश्यैतान् समवेतान् कुरूनिति तत्रापश्यत्सितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखिंस्तथा श्वशरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्ते सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विशीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वे मम स्वजनं कृष्णा युयुत्सं समुपस्थितं सीदन्त सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संंसते हस्तात्त्वच्चैव परिदह्यते न च शक्यों शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्ये न गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नो तन्नो राज्यं भोगसुखानि च तैमेव स्थिता युद्धे प्राणास्त्यक्त्वा धनानि च आचार्याः पितरः पुत्रास्तथैव च पितामहाः मातुलाश्वशुराः पौ पौत्रा शालासम्बन्धिनस्तथा एतान्नहन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किन् नु महीकृते निहत्य धार्तराष्ट्रान्नः का प्रीति स्याज्जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हि हि हत्वा सुखिनः माधव यद्यप्येतेन पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथन्नग्नेयमस्माभिः न कुलक्षय कृतम् दोषम् प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलम् कृत्स्नम् अधर्माभि अधर्माभिभवात् कृष्णप्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेयजायते वर्णसङ्करः सङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्मा कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्या मनुष्याणाञ्जनार्धन नरके नियतं वासो भवतीत्यनुशुश्रुम अहो बतमहत्पापं कर्तुं व्यवसिता वयं यद्राज हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युस्तन्मे क्षेमतरम् भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये उपाविशत् विसृज्य सशरञ्चापम् चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो अर्जुन नाम प्रथमोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु हरे कृष्ण